श्री जगदम्बाय नमः। अथ एकविंशोऽध्यायः। श्रीनारायण उवाच अतात श्रूयतां ब्रह्मन् गायत्र्याः पापनाशनं पुरश्चरणकं पुण्यं यथा इष्टफलदायकं पर्वत अग्रे नदीतीरे बिल्वमूले जलाशये गोष्ठे देवालये अश्वत्थे उद्याने तुलसीवने पुण्यक्षेत्रे गुरोः पार्श्वे चित्त एकाग्रे स्थले अपि च पुरश्चरणकृत् मन्त्री सिद्ध्यति एव न संशयः। यस्य कस्यापि मन्त्रस्य पुरश्चरणम् आरभेत व्याहृति त्रय संयुक्तां गायत्रीं च अयुतं जपेत। नृसिंह अर्कवराहाणां तान्त्रिकं वैदिकं तथा विना जप्त्वा तु गायत्रीं तत्सर्वं निष्फलं भवेत्। सर्वे शाक्ताः द्विजाः प्रोक्ताः न शैवा न च वैष्णवाः आदिशक्तिम् उपासन्ते गायत्रीं वेदमातरं मन्त्रं संशोध्य यत्नेन पुरश्चरणतत्परः। मन्त्रशोधनपूर्वाङ्गम् आत्मशोधनमुत्तमम्। आत्मतत्त्वशोधनाय 3 लक्षं प्रजपेत् बुधः अथवा च 1 लक्षं तु श्रुतिप्रोक्तेन वर्तमना। आत्मशुद्धिं विना कर्तुः जपहोमादिकाः क्रियाः निष्फलाः ताः तु विज्ञेयाः कारणं श्रुतिचोदितं। तपसा तापयेत् देहं पितॄन् देवांश्च तर्पयेत्। तपसा स्वर्गम् आप्नोति तपसा विन्दते महत्। क्षत्रियः बाहुवीर्येण तरेत् आपदः आत्मनः धनेन वैश्यः शूद्रः तु जपहोमैः द्विजोत्तमः। अथ एव तु विप्रेन्द्र तपः कुर्यात् प्रयत्नतः। शरीरशोषणं प्राहुः तापसाः तप उत्तमं शोधयेत् विधिमार्गेण कृष्णचान्द्रायणादिभिः। अथ अन्नशुद्धिकरणं वक्ष्यामि शृणु नारद। अयाचित उञ्च शुक्ल आख्य भिक्षावृत्ति चतुष्टयं तान्त्रिकैः वैदिकैः च एवं प्रोक्तानि अस्य विशुद्धता। भिक्षान्नं शुद्धमानीय कृत्वा भागचतुष्टयम्। एकं भागं द्विजेभ्यः तु गोग्रासः तु द्वितीयकः अतिथिभ्यः तृतीयस्तु तदूर्ध्वं तु स्वभार्ययोः आश्रमस्य यथा यस्य कृत्वा ग्रासविधिं क्रमात्। आदौ क्षिप्त्वा तु गोमूत्रं यथाशक्ति यथाक्रमं तदूर्ध्वं ग्राससंख्या स्यात्। वानप्रस्थगृहस्थयोः कुक्कुट अण्डप्रमाणं तु ग्रासमानं विधीयते। 8 ग्रासा गृहस्थस्य वनस्थस्य तद् अर्धकं। ब्रह्मचारी यथा इष्टं च गोमूत्रं विधिपूर्वकं प्रोक्षणं 9 वारं च 6 वारं च 3 निश्चिद्रं च करं कृत्वा सावित्रीं च तद् इति रुचं मन्त्रम् उच्चार्य मनसा प्रोक्षणे विधिरुच्यते। चौरः वा यदि चाण्डालः वैश्यः क्षत्रः तथैव च अन्यं दद्यात् यः कश्चित् अधमः विधिः उच्यते। शूद्रान्नं शूद्रसम्पर्कं शूद्रेण च सह अशनं ते यान्ति नरकं घोरं यावत् चन्द्रदिवाकरौ। गायत्री छन्दः मन्त्रस्य यथा संख्या अक्षराणि च तावत् लक्षाणि कर्तव्यं पुरश्चरणकं तथा। 32 लक्षमानं तु विश्वामित्रमतं तथा। जीवहीनः यथा देहः सर्वकर्मसु न क्षमः पुरश्चरणहीनः तु तथा मन्त्रः प्रकीर्तितः। ज्येष्ठ आषाढौ भाद्रप्रदं पौषं तु मलमासकम्। अङ्गारं शनिवारं च व्यतिपातं च वैधृतिम्। अष्टमी नवमीं षष्ठीं चतुर्थीं च त्रयोदशीं चतुर्दशीम् अमावास्यां प्रदोषं च तथा निशां यम अग्नि रुद्र सर्प इंद्र वसु श्रवण जन्मभं मेष कर्क तुला कुंभान् मकरं चैव वर्जयेत्। सर्वाणि एतानि वर्ज्यानि पुरश्चरणकर्मणि। चंद्र तार अनुकूले च शुक्लपक्षे विशेषतः पुरश्चरणकं कुर्यात् मन्त्रसिद्धिः प्रजायते। स्वस्तिवाचकं कुर्यात् नान्दिश्राद्धं यथाविधि। विप्रान् सन्तर्प्य यत्नेन भोजन आच्छादन आदिभिः आरभेतु। ततः पश्चात् अनुज्ञान पुरस्सरं प्रत्यङ्मुखः शिवस्थाने द्विजश्च अन्यतमे जपेत्। काशीपुरी च केदारः महाकालः अथ नासिकं त्रयम्बकं च महाक्षेत्रं पञ्चद्वीपा इमे भुवि। सर्वत्र एव हि दीपः तु कूर्मासनम् इति स्मृतम्। प्रारंभदिनम् आरभ्य समाप्ति दिवस अवधि न न्यूनं न अतिरिक्तं च जपं कुर्यात् दिने दिने नैरन्तर्येण कुर्वन्ति पुरश्चर्यां मुनीश्वराः। प्रातः आरभ्य विधिवत् जपेत् मध्यदिन अवधि
मनस्संहरणं शौचं ध्यानं मन्त्रार्थचिन्तनं गायत्री छन्दः मन्त्रस्य यथा संख्या अक्षराणि च तावत् लक्षाणि कर्तव्यं पुरश्चरणकं तथा जुह्यात् तद् अंशांशेन सघृतेन पयो अंधसा तिलैः पत्रैः प्रसूनैश्च यवैश्च मधुर अन्वितैः कुर्यात् दश अंशतः होमं ततः सिद्धः भवेत् मनुः गायत्री चैव संसेव्या धर्मकामार्थमोक्षदा नित्ये नैमित्तिके काम्ये त्रितये तु परायणः गायत्र्याः तु परं नास्ति इह लोके परत्र च मध्याह्नः मितबुक् मौनी त्रिस्नान अर्चन तत्परः जले लक्षत्रयं धीमान् अनन्यमानसक्रियः कर्मणा यः जपेत् पश्चात् कर्मभिः स्वेच्छया अपि वा यावत् कार्यं न सिद्ध्येत तु तावत् कुर्यात् जपादिकं सामान्य काम्य कर्मादौ यथावत् विधिः उच्यते आदित्यस्य उदये स्नात्वा सहस्रं प्रत्यहं जपेत् आयुरारोग्यमैश्वर्यं धनं च लभते ध्रुवं षण्मासं वा त्रिमासं वा वर्षान्ते सिद्धिमाप्नुयात् पद्मानां लक्षहोमेन घृताक्तानां हुताशने प्राप्नोति निखिलं मोक्षं सिद्ध्यति एव न संशयः मन्त्रसिद्धिं विना कर्तुः जपहोमादिकाः क्रियाः काम्यं वा यदि वा मोक्षः सर्वं तन्निष्फलं भवेत् 25 लक्षेण दध्ना क्षीरेण वाहुतात् स्वदेहे सिद्ध्यते जन्तुः महर्षीणां मतं तदा अष्टांगयोगसिद्ध्या च नरः प्राप्नोति यत्फलं तत्फलं सिद्धिमाप्नोति न अत्र कार्या विचारणा शक्तः वापि तु अशक्तः वा आहारं नियतं चरेत् षण्मासात् तस्य सिद्धिः स्यात् गुरुभक्तिरतः सदा एक अहं पंचगव्य अशि च एक अहं मारुताशनः एक अहं ब्राह्मण अन्न अशि गायत्री जपकृत् भवेत् स्नात्वा गंगादितीर्थेषु शतम् अन्तर्जले जपेत् शतेन आपः ततः पीत्वा सर्वपापैः प्रमुच्यते चान्द्रायणादिकृष्णस्य फलं प्राप्नोति निश्चितं राजा वा यदि वा विप्रः तपः कुर्यात् स्वके गृहे गृहस्थः ब्रह्मचारी वा वानप्रस्थः अथापि वा अधिकारपरत्वेन फलं यज्ञादिपूर्वकं श्रौतस्मार्थादिकं कर्म क्रियते मोक्षकांक्षिभिः स अग्निकश्च सदाचारः विधिवद्भिः च सुशिक्षितः ततः कुर्यात् प्रयत्नेन फलमूल उदकादिभिः भिक्षान्नं शुद्धम् अश्नीयात् अष्टौ ग्रासान् स्वयं भुजेत् एवं पुरश्चरणकं कृत्वा मन्त्रसिद्धिम् अवाप्नुयात् देवर्षे यद् अनुष्ठानात् दारिद्र्यं विलयं व्रजेत् यश्रुत्वापि च पुण्यानां महतीं सिद्धिम् आप्नुयात् इति श्रीमद्देवी भागवते महापुराणे 18सहस्रां संहितायाम् 11 स्कन्धे गायत्री पुरश्चरणविधिकथनं नाम 21ोऽध्यायः सर्वं जगदम्बार्पणमस्तु। अथ 22ोऽध्यायः श्रीनारायण उवाच अथ श्रूयतां ब्रह्मन् वैश्वेदेवविधानकं पुरश्चर्याप्रसङ्गेन ममापि स्मृतिम् आगतं देवयज्ञः ब्रह्मयज्ञः भूतयज्ञः तथैव च पितृयज्ञः मनुष्यस्य यज्ञश्चैव तु पंचमः पंचसूना गृहस्थस्य चुल्ली पेषणी उपस्करः खण्डनी च उदकुम्भश्च तेषां पापस्य शान्तये न चुल्यां न आयसे पात्रे न भूमौ न च कर्परे वैश्वेदेवं प्रकुर्वीत कुण्डे वा स्तण्डिले अपि वा न पाणिना न शूर्पेण न च मेद्य अजिनादिभिः मुखेन उपदमेत् अग्निं मुखादेव व्यजायत पटकेन भवेत् व्याधिः शूर्पेण धननाशनं पाणिना मृत्युमाप्नोति कर्मसिद्धिः मुखेन तु फलैः दधिघृतैः कुर्यात् मूल शाख उदकादिभिः अलाभे येन केनापि काष्ठमूलतृणादिभिः जुह्यात् सर्पिषा अव्यक्तं तैलचार विवर्जितं दधि अक्तं वा पायसाक्तं तद् अभावे अम्बसापि वा शुष्कैः पर्युषितैः कुष्ठी उच्छिष्टेन द्विषां वशी रुक्षैः दरिद्रतां याति क्षारं हुत्वा व्रजति अधः अंगारान् भस्म मिश्रांस्तु
निर्हृत्य उत्तरतः अनलात् जुह्यात् वैश्वे देवं तु न क्षारादि विमिश्रितम् अकृत्वा वैश्वे देवं तु यो भुङ्क्ते मूढधीः द्विजः स मूढः नरकं याति कालसूत्रम् अवाक्षिरः शिराः शाकं वा यदि वा पत्रं मूलं वा यदि वा फलं सङ्कल्पयेत् यद् आहारं तेन अग्नौ जुह्यात् अपि अकृते वैश्वे देवे तु भिक्षौ भिक्षार्थम् आगते उद्धृत्य वैश्वदेवार्थं भिक्षां दत्त्वा विसर्जयेत् वैश्वेदेव कृतं दोषं शक्तः भिक्षुः व्यपोहितुं न तु भिक्षुकृतं दोषं वैश्वेदेवः व्यपोहति यतिश्च ब्रह्मचारी च पक्व अन्न स्वामिनौ उभौ तयोः अन्नम् अदत्त्वा तु भुक्त्वा चान्द्रायणं चरेत् वैश्वेदेव अनन्तरं च गोग्रासं प्रतिपादयेत् तद्विधानं प्रवक्ष्यामि शृणु देवर्षि पूजित सुरभि वैष्णवी माता नित्यं विष्णुपदे स्थिता गोग्रासं च मया दत्तं सुरभे प्रतिगृह्यतां गोभ्यश्च नमः इत्येव पूजां कृत्वा गवे अर्पयेत् गोग्रासेन तु गोमाता सुरभिः सम्प्रसीदति ततो गोदोहनं कालं तिष्ठे चैव गृह अङ्गणे अतिथिः यस्य भग्न आशः गृहात् प्रतिनिवर्तते सः तस्मै दुष्कृतं तद्दत्त्वा पुण्यम् आदाय गच्छति माता पिता गुरुः भ्राता प्रजा दासः समाश्रितः अभ्यागतः अतिथिश्च अग्निः एते पोष्या उदाहृताः एवं ज्ञात्वा तु यः मोहात् न करोति गृहाश्रमं तस्य न अयं तु न परः लोकः भवति धर्मतः यत्फलं सोमयागेन प्राप्नोति धनवान् द्विजः सम्यक् पञ्चमहायज्ञैः दरिद्रः तेन च आप्नुयात् अथ प्राण अग्निहोत्रं तु भक्ष्यामि मुनिपुङ्गव यज्ञात्वा मुच्यते जन्तुः जन्म मृत्यु जरादिभिः परिज्ञानेन मुच्यन्ते नराः पातककिल्बिषैः विधिना भुज्यते येन मुच्येत स ऋणत्रयात् कुलानि उद्धरते विप्रः नरकात् 21 सर्वयज्ञफलप्राप्तिः सर्वलोकेषु गच्छति हृत्पुण्डरीक पुण्डरीकम् अरणिः मनः मन्तानसज्ञकं वायुः रज्ज्वा मथेत् अग्निं चक्षुः अध्वर्युः एव च तर्जनी मध्यमा अङ्गुष्ठैः प्राणस्य एव आहुतिं क्षिपेत् मध्यमा अनामिका अङ्गुष्ठैः अपानस्य आहुतिं क्षिपेत् कनिष्ठा अनात्मिका अङ्गुष्ठैः व्यानस्य तत् अनन्तरं कनिष्ठा तर्जनी अङ्गुष्ठैः उदानस्य आहुतिं क्षिपेत् सर्व अङ्गुलैः गृहीत्वा अन्नं समानस्य आहुतिं क्षिपेत् स्वाहा अन्तान् प्रणव आद्यांश्च नाम मन्त्रांश्च वैपठेत् मुखे च आवहनीयः तु हृदये गार्हपत्यकः नाभौ च दक्षिणाग्निः स्यात् अधः सभ्य आवसत्यकौ वाग्होता प्राणः उद्गाता चक्षुः अध्वर्युः एव च मनोब्रह्मा भवेत् श्रोत्रम् आग्नेयस्थान एव च अङ्गारः पशुः च अत्र प्रणवः पय ईरितं बुद्धिश्च पत्नी सम्प्रोक्ता यद् अधीनः गृहाश्रमे उरः वेदिस्तु रोमाणि दर्भाः स्युः सृक् स्रुवकरौ प्राणमन्त्रस्य च ऋषि रुक्मवर्णः क्षुदाग्निकः देवता आदित्य एव अत्र गायत्री छन्द उच्यते प्राणाय च तदा स्वाहा मंत्र अन्ते कीर्तयेतपि इदम् आदित्यदेवाय न मम इति वदेत् अपि अपानमन्त्रस्य तथा गोक्षीर धवलाकृतिः शुद्धाग्निः ऋषिरेव अत्र सोमः वै देवता स्मृता उष्णिक्छन्दः तथा अपानाय स्वाहा इत्यभिकीर्तये सोमाय इदं च न मम इति अत्र ऊहः परिकीर्तितः व्यानमन्त्रस्य च आख्यातः अम्बुजवर्णहुताशनः ऋषिरुक्तः देवता अग्निः अनुष्ठुप्छन्द ईरितं व्यानाय च तथा स्वाहा अग्निये इदं न मम इति अपि उदानमन्त्रस्य यथा तथा
शक्रगोप स वर्णकः ऋषिरग्निः समाख्यातः वायुर्वै देवता स्मृता बृहतीछन्दः आख्यातम् उदानाय च पूर्ववत् वायवे च इदं न मम एवं चैव उच्चरे द्विजः समानवायुमन्त्रस्य विद्युद्गणः विरूपकः ऋषिः अग्निः समाख्यातः पर्जन्यः देवतामता पङ्क्तिश्छन्दः समाख्यातं समानाय च पूर्ववत् पर्जन्याय इदम् इति उक्त्वा षष्ठीं चैव आहुतिं क्षिपेत् वैश्वानरो महान् अग्निः ऋषिः वै परिकीर्तितः गायत्री छन्द आख्यातं देवक तु आत्मा भवेदपि स्वाहान्ते मंत्र आख्यातः परमात्मन उच्चरेत् इदं न मम च इति एवं जातं प्राणाग्निहोत्रकम् एतत् ज्ञात्वा विधिं कृत्वा ब्रह्मभूयाय कल्पते प्राणाग्निहोत्र विद्यायीयं संक्षेपात् कथिता हि ते इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायाम् एकादशस्कन्धे वैश्वेदेवादिविधिनिरूपणं नाम द्वाविंशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। त्रयोविंशोऽध्यायः। श्रीनारायण उवाच अमृतापिदानम् एवम् उच्चार्य साधकोत्तमः उच्छिष्टभाग्भ्यः पात्रान्नं दद्यात् अन्ते विचक्षणः एके च अस्मत्कुले जाता दासदास्यः अन्नकाङ्क्षिणः ते सर्वे तृप्तिमायान्तु मया दत्तेन भूतले रौरवे अपुण्यनिलये पद्म अर्बुद निवासिनाम् अर्थिनाम् उदकं दत्तम् अक्षय्यम् उपतिष्ठतु पवित्रग्रन्थिम् उत्सृज्य मण्डले भुवि निक्षिपेत् पात्रे तु निक्षिपेत् यस्तु स विप्रः पङ्क्तिदूषकः उच्छिष्टः तेन संस्पृष्टः शुना शूद्रेण च द्विजः उपोष्य रजनीम् एकां पञ्चगव्येन शुध्यति अनुच्छिष्टेन संस्पृष्टैः स्नानमेव विधीयते एक आहुतिप्रदानेन कोटियज्ञफलं लभेत् पञ्चभिः पञ्चकोटीनां तद् अनन्तफलं स्मृतं प्राणाग्निहोत्रवेत्रेयो हि अन्नदानं करोति च दातुः चैव तु यत्पुण्यं भोक्तुश्चैव तु यत्फलं प्राप्नुतः तौ तदेव द्वौ उभौ तौ स्वर्गगामिनौ स पवित्रकरः भुङ्क्ते यस्तु विप्रः विधानतः ग्रासे ग्रासे फलं तस्य पञ्चगव्यसमं भवेत् पूजा कालत्रये नित्यं जपः तर्पणमेव च होमः ब्राह्मणभुक्तिश्च पुरश्चरणम् उच्यते अधशयानः धर्मात्मा जितक्रोधः जितेन्द्रियः लघुमिष्ठ हित अशी च विनीतः शान्तचेतसा नित्यं त्रिश्रवणस्नायी नित्यं स शुभभाषणः स्त्रीशूद्रपतितव्रात्य नास्तिकः उच्छिष्टभाषणं चाण्डालभाषणं चैव न कुर्यात् मुनिसत्तम नत्वा न एव च भाषेत जप होम अर्चनादिषु मैथुनस्य तथा आलापं तद्गोष्ठीमपि वर्जयेत् कर्मणा मनसा वाचा सर्व अवस्थासु सर्वदा सर्वत्र मैथुनत्यागः ब्रह्मचर्यं प्रचक्षते राज्ञश्चैव गृहस्थस्य ब्रह्मचर्यम् उदाहृतम् ऋतुस्नातेषु दारेषु संगतिः या विधानतः संस्कृतायां सा वर्णायां ऋतुं दृष्ट्वा प्रयत्नतः रात्रौ तु गमनं कार्यं ब्रह्मचर्यं हरेत् न तत् ऋणत्रयम् असंशोध्य तु उत्पाद्य सुतानपि तथा यज्ञान् अनिष्ट्वा च मोक्षम् इच्छन् व्रजति अधः अजागलस्य यज्जन्म तज्जन्म श्रुतिचोदितम् अतः कार्यं तु विप्रेन्द्र ऋणत्रय विशोधनं ते देवानां ऋषीणां च पितॄणां ऋणिनः तथा ऋषिभ्यः ब्रह्मचर्येण पितृभ्यस्तु तिल उदकैः मुच्येत् यज्ञेन देवेभ्यः स्व आश्रमं धर्मम् आचरेत् क्षीर आहारी फल अशी वा शाक अशी वा हविष्यभुक् भिक्षा अशी वा जपेत् विद्वान् कृष्ण चान्द्रायण आदिकृत लवणं चारम् अम्लं च गृञ्जनं कांस्यभोजनं ताम्बूलं च द्विभुक्तं च दुष्टवासः प्रमत्तनं श्रुतिस्मृतिविरोधं च जपं रात्रौ विवर्जयेत् वृतानकालं गमयेत् द्यूतस्त्री स्वापवादतः गमयेत् देवता पूजा स्तोत्र आगम विलोकनैः
भूषय्या ब्रह्मचारित्वं मौनचर्या तथैव च नित्यं त्रिश्रवणस्नानं शूद्रकर्म विवर्जनं नित्या पूजा नित्यदानम् आनन्दस्तुतिकीर्तनं नैमित्तिक अर्चनं चैव विश्वासः गुरुदेवयोः जपनिष्ठस्य धर्मा ये द्वादश एतेषु सिद्धिदाः नित्यं सूर्यम् उपस्थाय तस्य च अभिमुखः जपेत् देवता प्रतिमा आदौ वा वह्नौ वा अभ्यर्च्य तन्मुखः स्नान पूजा जप ध्यान होम तर्पण तत्परः निष्कामः देवतायां च सर्वकर्म निवेदकः एवमादींश्च नियमान् पुरश्चरणकृत् चरेत् तस्मात् द्विजः प्रसन्नात्मा जप होम परायणः तपसि अध्ययने युक्तः भवेत् भूत अनुकम्पकः तपसा स्वर्गम् आप्नोति तपसा विन्दते महत् तपोयुक्तस्य सिद्ध्यन्ति कर्माणि नियतात्मनः विद्वेषणं संहरणं मारणं रोगनाशनं येन अथ ऋषिणा यदर्थं देवताः स्तुताः स कामः समृद्ध्येत तेषां तथा तानि कर्माणि वक्ष्यामि विधानानि च कर्मणां पुरश्चरणम् आदौ च कर्मणां सिद्धिकारकं स्वाध्याय अभ्यसनस्य आदौ प्राजापत्यं चरेद्विजः केशश्मश्रु लोम नखान् वापयित्वा ततः शुचि तिष्ठेत् अहनि रात्रौ तु शुचिः आसीत् वाग्यतः सत्यवादी पवित्राणि जपेत् व्याहृतयः तथा ओंकाराद्याः तु ता जप्त्वा सावित्रीं च तद् इति रुचम् अपोहिष्ठ इति सूक्तं च पवित्रं पापनाशनं पुनन्त्यः स्वस्तिमत्यश्च पावमान्यः तथैव च सर्वत्र एतत् प्रयोक्तव्यम् आदौ अन्ते च कर्मणाम् असहस्रात् अशतात् अपि आदशात् अथवा जपेत् ओंकारं व्याहृतिः तिस्रः सावित्री अथवा अयुतं तर्पयित्वा अद्भिः आचार्यान् ऋषीन् छन्दांसि देवताः अनार्येण न भाषेत शूद्रेण अपि न गर्हितैः न अपि च उदक्यया वध्वा पतितैः न अन्त्यजैः नृभिः न देव ब्राह्मण द्विष्टैः न आचार्य गुरु निंदकैः न मातृपितृ विद्विष्टैः न अवमन्येत कञ्चन कृष्णाणमेव सर्वेषां विधिः उक्तः अनुपूर्वशः प्राजापत्यस्य कृष्णस्य तथा सान्तपनस्य च पराकस्य च कृष्णस्य विधिः चान्द्रायणस्य च पञ्चभिः पातकैः सर्वैः दुष्कृतैश्च प्रमुच्यते तप्तकृष्णेन सर्वाणि पापानि दहति क्षणात् त्रिभिः चान्द्रायणैः पूतः ब्रह्मलोकं समश्नुते अष्टभिः देवताः साक्षात् पश्येत वरदाः तदा छन्दांसि दशभिः ज्ञात्वा सर्वान् कामान् समश्नुते त्रयहं प्रातः त्रयहं सायं त्रयहम् अद्यात् अयाचितं त्रयहं परं च न अश्नीयात् प्राजापत्यं चरेद्विजः गोमूत्रं गोमयं क्षीरं दधि सर्पी कुशोदकम् एकरात्र उपवासश्च कृष्णं सान्तपनं स्मृतम् एकं ग्रासमश्नीयात् अहानि त्रीणि पूर्ववत् त्रयहं च उपवसेत् इत्थम् अतिकृष्णं चरेद्विजः एवमेव त्रिभिः युक्तं महासन्तापनं स्मृतं तप्तकृष्णं चरन् विप्रः जलक्षीर घृत अनिलान् प्रतित्रयहं पिबेत उष्णान् सकृत्स्नायी समाहितः नियतः तु पिबेतापः प्राजापत्यविधिः स्मृतः यथात्मनः अप्रमत्तस्य द्वादश अहम् अभोजनं पराकः नाम कृष्णो अयं सर्वपाप प्रणोदनः एकं तु ग्रसेत् पिण्डं कृष्णे शुक्ले च वर्धयेत् अमावास्यां तु भुञ्जीत एवं चान्द्रायणे विधिः उपस्पृश्य त्रिश्रवणम् एतत् चान्द्रायणं स्मृतं चतुरः प्रातः अश्नीयात् विप्रः पिण्डान् कृत अन्हिकः चतुरः अस्तमिते सूर्ये शिशु चान्द्रायणं स्मृतम् अष्टौ सम् अश्नीयात् पिण्डान् मध्यन्दिने स्थिते नियतात्मा हविष्यस्य यति चान्द्रायणं व्रतम् एतत् रुद्राः तथा आदित्याः बसवश्च चरन्तिः सर्वे कुशलिनः देवाः मरुतश्च भुवासः एकं सप्तरात्रेण पुनाति विधिवत्कृतं त्वग् असृक्पिशित अस्तीनि
मेदो मज्जा वसातदा एकं सप्तरात्रेण शुध्यति एव न संशयः एभिः वृतैः विभूतात्मा कर्म कुर्वीत नित्यशः एवं शुद्धस्य कर्माणि सिद्ध्यन्ति एव न संशयः शुद्धात्मा कर्म कुर्वीत सत्यवादी जितेन्द्रियः इष्टान् कामान् ततः सर्वान् सम्प्राप्नोति न संशयः त्रिरात्रमेव उपवसेत् रहितः सर्वकर्मणा त्रीणि नक्तानि वा कुर्यात् ततः कर्म समारभेत् एवं विधानं कथितं पुरश्चर्या फलप्रदं गायत्र्याश्च पुरश्चर्या सर्वकामप्रदायिनी कथिता तव देवर्षे महापापविनाशिनी आदौ कुर्यात् व्रतं मन्त्री देहशोधनकारकं पुरश्चर्यां ततः कुर्यात् समस्तफलभाग् भवेत् इति ते कथितं गुह्यं पुरश्चर्यविधानकम् एतत् परस्मै न वाच्यं श्रुतिसारं यतस्मृतम् इति श्रीमद्देवी भागवते महापुराणे अष्टादशसाहस्र्यां संहितायाम् एकादशस्कन्धे सप्तकृष्ण आदिलक्षणवर्णनं नाम त्रयोविंशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ चतुर्विंशोऽध्यायः। नारद उवाच नारायण महाभाग गायत्र्याः तु समासतः शान्त्यादिकान् प्रयोगांस्तु वदस्व करुणानिधे। श्रीनारायण उवाच अधिगुह्यम् इदं पृष्टं त्वया ब्रह्मतनु उद्भव न कस्यापि च वक्तव्यं दुष्टाय पिशुनाय च अत शान्तिः पयो आक्ताभिः समिद्भिः जुह्यात् द्विजः शमी समिद्भिः शाम्यन्ति भूतरोगग्रहादयः आर्द्राभिः क्षीरवृक्षस्य समिद्भिः जुह्याद्विजः जुह्यात् शकलैः वापि भूतरोगादिशान्तये जलेन तर्पयेत् सूर्यं प्राणिभ्यां शान्तिम् आप्नुयात् जानुदग्ने जले जप्त्वा सर्वान् दोषान् शमं नयेत् कण्ठदग्ने जले जप्त्वा मुच्येत् प्राणान्तिकात् भयात् सर्वेभ्यः शान्तिकर्मेभ्यः निमज्य अप्सु जपः स्मृतः सौवर्णे राजते वापि पात्रे ताम्रमये अपि वा क्षीरवृक्षमये वापि निर्वृणे मृण्मयेऽपि वा सहस्रं पञ्चगव्येन हुत्वा सज्वलिते अनले क्षीरवृक्षमयैः काष्ठैः शेषं सम्पादये शनैः प्रत्याहुतिं स्पृशं जप्त्वा सहस्रं पात्रसंस्थितं तेन तं प्रोचयेत् देशं कुशैः मन्त्रम् अनुस्मरन् बलिं किरन् तस्मिन् ध्यायेतु परदेवताम् अभिचार समुत्पन्ना कृत्या पापं च नश्यति देवभूत पिशाच आध्यान् यदि एवं कुरुते वशे गृहं ग्रामं पुरं राष्ट्रं सर्वं तेभ्यः विमुच्यते निकेन मुच्यते तेभ्यः लिखने मध्यतः अपि च मण्डले शूलम् आलिख्य पूर्वोक्ते च क्रमे अपि वा अभिमन्त्र्य सहस्रं तत् निकनेत् सर्वशान्तये सौवर्णं राजतं वापि कुम्भं ताम्रमयं च वा मृण्मयं वा नवं दिव्यं सूत्रवेष्टितम् अव्रणं स्तण्डिले सैकते स्थाप्य पूरयेत् मन्त्रविज्जलैः दिग्भ्यः आकृत्य तीर्थानि चतस्रुभ्यः द्विजोत्तमैः एलाचन्दनकर्पूर जातिपाटलमल्लिकाः बिल्वपत्रं तथा क्रान्तां देवी व्रीह यवां स्थिलान् सर्षपान् क्षीरवृक्षाणां प्रवालानि च निक्षिपेत् सर्वाणि अभिविधाय एवं कुशकूर्च समन्वितं स्नातः समाहितः विप्रः सहस्रं मन्त्रयेद्बुधः दिक्षु सौरान् अधीरन् मन्त्रान् विप्रः त्रयीविधः प्रोक्षयेत् पाययेत् एनं नीरं तेन अभिषिञ्चयेत् भूतरोग अभिचारेभ्यः स निर्मुक्तः सुखी भवेत् अभिषेकेण मुच्येत मृत्योः आस्यगतः नरः अवश्यं कारयेत विद्वान् राजा दीर्घं जिजीविषुः गावः देयाश्च ऋद्विग्भ्यः अभिषेके शतं मुने दक्षिणा येन वा तुष्टिः यथाशक्त्या अथवा भवेत् जपेत् अश्वत्थम् आलभ्य मन्दवारे शतं द्विजः भूतरोग आभिचारेभ्यः मुच्यते महतो भयात् गुडूच्याः
पर्वविच्छिन्नाः पयो अक्था जुहुयाद्विजः एवं मृत्युञ्जयः होमः सर्वव्याधिविनाशनः आम्रस्य जुहुयात् पत्रैः पयो अक्तैः ज्वरशान्तये वचाभिः पयसा अक्ताभिः क्षयं हुत्वा विनाशयेत् मधुत्रितय होमेन राजयक्ष्मा विनश्यति निवेद्य भास्कराय अन्नं पायसं होमपूर्वकं राज्यक्षमा अभिभूतं च राजयक्ष्मा अभिभूतं च प्राशयेत् शान्तिम् आप्नुयात् लताः पर्वसु विच्छिद्य सोमस्य जुहुयाद्विजः सोमे सूर्येण संयुक्ते पयो अक्ताः क्षयशान्तये कुसुमैः शङ्खवृक्षस्य हुत्वा कुष्ठं विनाशयेत् अपस्मारविनाशः स्यात् अपमार्गस्य तण्डुलैः क्षीरवृक्षसमित् होमात् उन्मादो अपि विनश्यति औदुम्बरसमिद्धहोमात् अतिमेघः क्षयं व्रजेत् प्रमेहं शमयेत् हुत्वा मधुना इक्षुरसेन वा मधुत्रितयहोमेन नयेत् शान्तिं मसूरिकां कपिला सर्पिषा हुत्वा नयेत् शान्तिं मसूरिकाम् उदुम्बर वट अश्वत्थैः गो गज अश्व आमयं हरेत् पिपील मधुवल्मीके गृहे जाते शतं शतं शमी समिद्भिः अन्नेन सर्पिषा जुहुयाद्विजः तदुत्थं शान्तिम् आयाति शेषैः तत्र बलिं हरेत् अभ्रस्तनित भूकम्प आलक्ष्य आदौ वनवेतसः सप्त अहं जुहुयात् एवं राष्ट्रे राज्यं सुखी भवेत् यां दिशं शतजप्तेन लोष्टेन अभिप्रताडयेत् ततो अग्निमारुत अरिभ्यः भयं तस्य विनश्यति मनसा एव जपेत् येनां बद्धः मुच्येत बन्धनात् भूतरोगविषादिभ्यः स्पृशन् जप्त्वा विमोचयेत् भूतादिभ्यः विमुच्येत जलं पीत्वा अभिमन्त्र्य शतं भस्म न्यसेत् भूतादिशान्तये शिरसा धारयेत् भस्म मन्त्रयित्वा तद् इति रुचा सर्वव्याधिविनिर्मुक्तः सुखी जीवेत् शतं समाः अशक्तः कारयेत् शान्तिं विप्रं दत्त्वा तु दक्षिणाम् अत पुष्टिं श्रियं लक्ष्मीं पुष्पैः हुत्वा आप्नुयात् द्विजः श्रीकामः जुहुयात् पद्मैः रक्तैः श्रियम् अवाप्नुयात् हुत्वा श्रियम् अवाप्नोति जातिपुष्पैः नवैः शुभैः शालितण्डुलहोमेन श्रियम् आप्नोति पुष्कलां समिद्भिः बिल्ववृक्षस्य हुत्वा श्रियम् अवाप्नुयात् बिल्वस्य शकलैः हुत्वा पत्रैः पुष्पैः फलैरपि श्रियम् आप्नोति परमां मूलस्य शकलैरपि समिद्भिः बिल्ववृक्षस्य पायसेन च सर्पिषा शतं शतं च सप्ताहं हुत्वा श्रियमवाप्नुयात् लाजैः त्रिमधुर उपेतैः होमे कन्याम् अवाप्नुयात् अनेन विधिना कन्यावरम् आप्नोति वाञ्छितं रक्त उत्पलशतं हुत्वा सप्ताहं हेम च आप्नुयात् सूर्यबिम्बे जलं हुत्वा जलस्थं हेम च आप्नुयात् अन्नं हुत्वा आप्नुयात् अन्नं व्रीहिपतिः भवेत् करीषचूर्णैः वत्सस्य हुत्वा पशुम् अवाप्नुयात् प्रियङ्गुपायस आज्यैश्च भवेत् होमादिभिः प्रजा निवेद्य भास्कराय अन्नं पायसं होमपूर्वकं भोजयेत् तद् ऋतुस्नातां पुत्रं परम् अवाप्नुयात् स प्ररोहाभिः आर्द्राभिः आयुः हुत्वा समाप्नुयात् समिद्भिः क्षीरवृक्षस्य हुत्वा आयुषम् अवाप्नुयात् स प्ररोहाभिः आर्द्राभिः रक्ताभिः मधुरत्रयैः व्रीहीणां च शतं हुत्वा हेम च आयुः अवाप्नुयात् सुवर्णकुड्मलं हुत्वा शतम् आयुः अवाप्नुयात्
दूर्वाभिः पयसा वापि मधुना सर्पिषापि वा शतं शतं च सप्ताहम् अपमृत्युं व्यपोहति शमी समिद्भिः अन्नेन पयसा वाच सर्पिषा शतं शतं च सप्ताहम् अपमृत्युं व्यपोहति न्यग्रोध समिदः हुत्वा पायसं होमये ततः शतं शतं च सप्ताहम् अपमृत्युं व्यपोहति क्षीर आहारः जपेत् मृत्योः सप्ताहात् विजयी भवेत् अनश्नन् वाग्यतः जप्त्वा त्रिरात्रम् उच्यते यमात् निमज्य अप्सु जपेत् एवं सद्यः मृत्योः विमुच्यते जपेत् बिल्वं समाश्रित्य मासं राज्यम् अवाप्नुयात् बिल्वं हुत्वा आप्नुयात् राज्यं समूलफलपल्लवं हुत्वा पद्मशतं मासं राज्यम् आप्नोति अकण्टकं यवागुं ग्रामम् आप्नोति हुत्वा शालिसमन्वितम् अश्वत्थसमिदः हुत्वा युद्धादौ जयमाप्नुयात् अर्कस्य समिदः हुत्वा सर्वत्र विजयी भवेत् संयुक्तैः पयसा पत्रैः पुष्पैः वा वेतसस्य च पायसेन शतं हुत्वा सप्ताहं वृष्टिमाप्नुयात् नाभिदग्ने जले जप्त्वा सप्ताहं वृष्टिमाप्नुयात् जले भस्मशतं हुत्वा महावृष्टिं निवारयेत् पालाशाभिः अवाप्नोति समिद्भिः ब्रह्मवर्चसं पलाशकुसुमैः हुत्वा सर्वम् इष्टम् अवाप्नुयात् पयो हुत्वा आप्नुयात् मेधाम् आज्यं बुद्धिम् अवाप्नुयात् अभिमन्त्र्य पिबेत् बाह्यं रसं मेधाम् अवाप्नुयात् पुष्पहोमे भवेत् वासः तन्तुभिः तद्विदं पठं लवणं मधुसम्मिश्रं हुत्वा इष्टं वशम् आनयेत् नयेत् इष्टं वशं हुत्वा लक्ष्मीपुष्पैः मधुप्लुतैः नित्यम् अञ्जलिना आत्मानम् अभिषिञ्चेत् जले स्थितः मतिम् आरोग्यम् आयुषम् अग्र्यं स्वास्थ्यम् अवाप्नुयात् कुर्याद् विप्रः अन्यम् उद्दिश्य सः अपि पुष्टिम् अवाप्नुयात् अतः चारुविधिः मासं सहस्रं प्रत्यहं जपेत् आयुष्कामः शुचौ देशे प्राप्नुयात् आयुः उत्तमम् आयुरारोग्यकामः तु जपेत् मासद्वयं द्विजः भवेत् आयुषम् आरोग्यं श्रियै मासत्रयं जपेत् आयुः श्रीपुत्रधाराद्याः चतुर्भिश्च यशो जपात् पुत्रधारा आयुरारोग्यं श्रियं विद्यां च पञ्चभिः एवमेव उत्तरान् कामान् मासैः एव उत्तरोत्तरैः व्रजेत् एकपादः जपेत् ऊर्ध्वबाहुः स्थित्वा निराश्रयः मासं शतत्रयं विप्रः सर्वान् कामान् अवाप्नुयात् एवं शतोत्तरं जप्त्वा सहस्रं सर्वम् आप्नुयात् रुद्ध्वा प्राणम् अपानं च जपेत् मासं शतत्रयं यद् इच्छेत् तद् अवाप्नोति सहस्रात् परम् आप्नुयात् एकपादः जपेत् ऊर्ध्वबाहु रुद्ध्वा अनिलं वशः मासं शतम् अवाप्नोति यदिच्छेत् इति कौशिकः एवं शतत्रयं जप्त्वा सहस्रं सर्वम् आप्नुयात् निमज्य अप्सु जपेत् मासं शतम् इष्टम् अवाप्नुयात् एवं शतत्रयं जप्त्वा सहस्रं सर्वम् आप्नुयात् एकपादः जपेत् ऊर्ध्वबाहु रुद्ध्वा निराश्रयः नक्तम् अश्नन् हविष्य अन्नं वत्सरात् ऋषितां यीयात् गीः अमोघा भवेद् एवं जप्त्वा संवत्सरद्वयं त्रिवत्सरं जपेत् एवं भवेत् त्रैकालदर्शनम् आयाति भगवान् देवः चतुस्संवत्सरं जपेत् पञ्चभिः वत्सरैः एवं अणिमादिगुणः भवेत् एवं षड्वत्सरं जप्त्वा कामरूपित्वम् आप्नुयात् सप्तभिः वत्सरैः एवम् अमरत्वम् अवाप्नुयात् मनुत्वं नवभिः सिद्धिम् इन्द्रत्वं दशभिः भवेत् एकादशभिः आप्नोति प्राजापत्यं सुवत्सरैः ब्रह्मत्वं प्राप्नुयात् एवं जप्त्वा द्वादशवत्सरान् एतेन एव जिता लोकाः तपसा नारदादिभिः शाकमन्ये परे मूलं फलम् अन्ये पयः परे घृतम् अन्ये परे सोमम् अपरे चरुवृत्तयः ऋषयः पक्षम् अश्नन्ति केचिद् बैक्ष्य अशिनः अहनि हविष्यम् अपरे अश्नन्तः
कुर्वन्ति एव परन्तपः अथ शुद्ध्यै रहस्यानां त्रिसहस्रं जपेद्विजः मासं शुद्धः भवेत् स्तेयात् सुवर्णस्य द्विजोत्तमः जपेन मासं त्रिसहस्रं सुरापः शुद्धिमाप्नुयात् मासं जपे त्रिसहस्रं शुचिः स्यात् गुरुतल्पकः त्रिसहस्रं जपेत् मासं कुटीं कृत्वा वने वसन् ब्रह्मः मुच्यते पापात् इति कौशिकभाषितं 12 अहं निमज्य अप्सु सहस्रं प्रत्यहं जपेत् मुच्येरन् अम्हसः सर्वे महापातकिनो द्विजाः त्रिसहस्रं जपेत् मासं प्राणान् आयम्य भाग्यतः महापातकयुक्तः वा मुच्यते महतो भयात् प्राणायामसहस्रेण ब्रह्महापि विशुध्यति षट्कृत्वः तु अभ्यसेत् ऊर्ध्वं प्राणापानौ समाहितः प्राणायामः भवेत् एष सर्वपापप्रणाशनः सहस्रम् अभ्यसेत् मासं क्षितिपः शुचिताम् इयात् 12 अहं त्रिसहस्रं जपेत् हि गोवदे द्विजः अगम्यागमनस्तेय हनन अभक्ष्य भक्षणे 10 सहस्रम् अभ्यस्ता गायत्री शोधयेत् द्विजं प्राणायामशतं कृत्वा मुच्यते सर्वकिल्बिषात् सर्वेषाम् एव पापानां संकरे सति शुद्धये सहस्रम् अभ्यसेत् मासं नित्यजापि वने वसन् उपवास समं जप्यं 3सहस्रं तद् इति रुचं 24 सहस्रम् अभ्यस्तात् कृत्स्रसंहिता 64 सहस्राणि चान्द्रायण समानि तु शतकृत्वः अभ्यसेत् नित्यं प्राणान् आयम्य सन्ध्ययोः तद्दिति रुचम् अवाप्नोति सर्वपापक्षयं परं निमज्य अप्सु जपेत् नित्यं शतकृत्वः तद् इति रुचं ध्याये देवीं सूर्यरूपां सर्वपापैः प्रमुच्यते इति ते सम्यक् आख्याताः शान्तिशुद्ध्यादिकल्पनाः रहस्य अतिरहस्याः च गोपनीयाः त्वया सदा इति संक्षेपतः प्रोक्तः सदाचारस्य संग्रहः विधिना आचरणात् अस्य माया दुर्गा प्रसीदति नैमित्तिकं च नित्यं च काम्यं कर्म यथाविधि आचरेत् मनुजः सो अयं मुक्तिफल आप्तिभाक् आचारः प्रथमः धर्मः धर्मस्य प्रभुः ईश्वरी इत्युक्तं सर्वशास्त्रेषु सदाचारफलं महत् आचारवान् सदा पूतः सदैव आचारवान् सुखी आचारवान् सदा धन्यः सत्यं सत्यं च नारद देवी प्रसादजनकं सदाचारविधानकं यदपि शृणुयात् मर्त्यः महासम्पत्तिसौख्यभाक् सदाचारेण सिद्धेच्छ ऐहिक आमुष्मिकं सुखं तदेव ते मया प्रोक्तं किम् अन्यत् श्रोतुम् इच्छसि इति श्रीमद्देवी भागवते महापुराणे 18सहस्र्यां संहितायाम् 11 स्कन्धे सदाचारनिरूपणं नाम 24 11 स्कन्धः समाप्तः सर्वं जगदम्बार्पणमस्तु।